क्रियते ततः सायं दोहनं पशूनां भवति अपरे द्युः दधि सिद्ध साधनाय दधिहविषः सिद्ध्यर्थं सायं दोहनं भवेत् तदर्थम् इदानीं या शाखा आहृता तां शाखां दर्भैः त्रिवृद्दर्भमयैः पवित्रैः परिवेष्टयति ततो प्रातः कर्म वेदीनाम् आयतनानां संस्कारः क्रियते ततो प्रातः अन्नाधानाख्यं कर्म संतिष्ठते रात्रौ सायन्दोहः भवति हुते सायमग्निहोत्रे सायन्दोहं दोहयति सायमग्निहोत्रं यजमानः जुहोति ततः अध्वर्यो दध्यर्थं सायं दोहं पशूनां क्षीरस्य पशुभ्यः क्षीरस्य निर्वर्तनं करोति तत्र कुम्भिः मृण्मयी कुम्भिः भवति तां कुम्भीम् आह्वनीये प्रतिष्ठापयति तत्र शुन्धद्दन्दैव्याय कर्मणे देवयज्यायै इत्यनुवाकः तस्मिन् कर्मणि विनियुक्तः प्रथमं प्रोक्षणं पात्राणां मातरिश्वनो घर्मोऽसि इत्यनेन अग्नौ क्षीरस्य तपनार्थं कुम्भीयाः अधिश्रयणम् एकैकं अङ्गाराणां कुम्भ्याः परितः निधानं ततः दोग्धा पशुं गां दोग्धि षडवरार्ध्याः गावः दोग्धव्याः इति सूत्रकारस्य अभिप्रायः मन्त्रेण तिस्रः गाः दोग्धि एकैकां गां दुग्ध्वा तां स्तौति तत्र मन्त्रेऽपि विशेषः दर्शितः कामधुक्षः प्रणोब्रूहि इन्द्राय हविरिन्द्रियम् इति अध्वर्युः पृच्छति दोग्धारं काम अधुक्षः इन्द्राय हविः यद्हविः भवता निष्पादितं पयोरूपं तत्र तदर्थं काम अधुक्षः इति सः इमां गङ्गां नाम्नीम् इति वदति यस्यां गवि देवानां मनुष्याणाञ्च हितं पयः अस्ति तादृशीं गाम् अहम् अदुहं तदा अध्वर्युः सा विश्वायुः इति स्तौति विश्वायुः विश्वायुशब्देन विश्वम् आयुः अन्नं यस्यां पृथिव्यां सा विश्वायुः इति पृथिवी उच्यते तादृशपृथिवीरूपिणी असि इति गामेव इदानीं स्तौति देवताभ्यः हविर्दत्त्वा सा गौः तादृशी सम्पन्ना यतः यज्ञेन सर्वस्य जगतः अपि उपकारः अस्ति इति प्रसिद्धं श्रुतिस्मृतिषु अतः तस्य हविषः निष्पादिका गौरपि पृथिवीरूपेण स्तूयते इति नैव विसंवादः ततो कुम्भ्यां पयः आसिञ्चति देवस्त्वा सविता पुनातु इति तत्र ये याः विप्रुषः बहिः स्कन्दन्ति हुतस्तोको हुतो द्रप्स इति तासाम् अनुमन्त्रणं क्रियते ता अपि हुता भवेयुः इति श्रुतेर अर्थः एवमेव द्वितीयां गां दोग्धि तृतीयां गां दोग्धि सा विश्वव्यचाः इति द्वितीयायाः गोः स्तुतिः विश्वव्यचा इति विश्वं व्यचति सर्वत्र अन्तरिक्षं व्याप्तं तादृग्रूपमसि इति गौः स्तूयते विश्वकर्मा इति विश्वानि कर्माणि कर्मफलानि
यद या जुलो जौः अस्ति स्वर्गलोक यः स्वर्गलोकः सर्वैः कर्मभिः अभिनिष्पाद्यते तादृश स्वर्गलोकरूपा असि एषा गौः इति सा विश्वकर्मा इति तृतीयां गां स्तौति. एवं रात्रौ गवां दोहनं कृत्वा ततः तापयित्वा ततो शीतीकृत्य दध्ना आतनक्ति परेद्युः दधिसम्पादनाय. एवं प्रथमदिनस्य कर्म सन्तिष्ठते. तत्र सायन्दोहनानन्तरम् अध्वर्युः अग्न्योः आहवनीयगारवतीयोः अथवा गारवत्यदक्षिणाग्नि आहवनीयानाम् अग्नीनां वा परिस्तरणं करोति. तत्र परिस्तृणीतपरिधत्ताग्निमिति तस्य परिस्तरणस्य मन्त्रः श्रुतौ उक्तः. तत्र अर्थवादे श्रुतिः एवं विवृणोति, उपस्तीर्यः पूर्वश्चाग्निः अपरश्च इत्याहुः. पूर्वः अग्निः आहवनीयाग्निः, अपरोऽग्निः गार्हवत्याग्निः, उपस्तीर्यः. कुतः परिस्तीर्णं कर्तव्यं? मनुष्या इन्वयि उपस्तीर्णम् इच्छन्ति. मनुष्या अपि उपस्तीर्णं तत्र आसना उपवेशार्थम् उपवेशनसमये यदधस्तात् स्थीर्यते तत् उपस्तीर्णमिति. तद् मनुष्या अपि इच्छन्ति. किमु देवाः, देवान् प्रति यत् किमु वक्तव्यं, तेषाम् उपस्तरणम् आवश्यकमिति. येषां नव अवसानं, येषां देवानां नूतनम् अवसानम् आयतनम्, अतः तेषां नूतन आयतने तेषाम् उपस्तरणस्य आवश्यकता भवत्येव. अतः अध्वर्युः उभयोरग्न्योः अथवा अग्नित्रयस्यापि उपस्तरणं करोति, परिस्तृणाति. ततो यजमानः उभावग्नि उपस्तृणते देवता उपवसन्तु मे अहं ग्राम्यानुपवसामि मह्यं गोपतये पशून् इति परिस्तीर्यमाणेषु अग्निषु अनुमन्त्रणं वदति. अहं ग्राम्यानुपवसामि, ग्राम्यान् धान्यान् ग्राम्यान् ओदनान् अहम् उपवसामि, तान् न भक्षयामि इति नियमं गृह्णाति. अत्र श्रुतौ विशेषो दर्शितः. उपास्मिंश्वो यक्ष्यमाने देवता वसन्ति य एवं विद्वानग्निमुपस्तृणाति यजमानेन ग्राम्याश्च पशवो वरुध्या आरण्याश्चेत्याहुर्यद्ग्राम्यानुपवसति तेन ग्राम्यानवरुन्धे यदारण्यस्याश्नाति तेनारण्यान्. अस्मिन् श्वो यक्ष्यमाणे देवताः उपवसन्ति. यजमानः श्वः अहं यागं करिष्यामि इति यदा सङ्कल्पं करोति तदा अस्य गृहे देवताः उपवसन्ति, आगत्य तस्य समीपे वसन्ति. अतः सूत्रकारेणापि उक्तं सः गार्हवत्यायतने अवनीयागारे वा शेते इति. देवाः यत्र भवन्ति तेषां समीपे एव अस्माभिरपि स्थातव्यं. ते यदा अस्माकम् आतिथ्यग्रहणार्थम् आगताः तादृशदेवानां सान्निध्ये सति कथम् अन्यत्र वयं भवेम? ईदृशी भावना श्रुत्या अत्र दर्शिता. यजमानेन ग्राम्याश्च पशवः अवरुध्याः आरण्याश्च इत्याहुः. ब्रह्मवादिनः वदन्ति यजमानः ग्राम्यान् पशूनपि प्राप्नुयात्, आरण्यान् पशूनपि प्राप्नुयात्. यद् ग्राम्यानुपवसति, ग्राम्यान् धान्यान् यदा उपवसति ओदनान्, एषः यदा तस्य भक्षणं त्यजति तेन ग्राम्यान् पशून् अवरुन्धे प्राप्नोति. यद् आरण्यस्य अश्नाति, यदा आरण्यान् धान्यान् अश्नाति भक्षयति अन्नरूपेण तेन आरण्यान् पशून् अवरुन्धे. यद् अनाश्वानुपवसेत्, यदि सः किमपि न भक्षयामि इति सर्वस्यापि उपवासं करोति, पितृदेवत्य स्यात् एतत् कर्म, पितृदैवत्यं भवेत्. अनेन इदमपि सूचितं भवति यत्र यत्र पितृदैवत्यं कर्म अस्ति तत्र पूर्वेद्युः पूर्णरूपेण तस्य पूर्वं पूर्णरूपेण उपवासः कर्तव्यः इत्येष धर्मोऽपि अत्र श्रुत्या दर्शितः.
आरण्यस्याश्नाति अतः अशनं कर्तव्यमेव यत्किमपि तदर्थम् आरण्यस्य अश्नाति इन्द्रियं वै आरण्यम् आरण्यं धान्यं शक्तिरूपम् इन्द्रियम् इन्द्रियपोषकमस्ति इन्द्रियमेव आत्मन्धत्ते तेन बलिष्ठेन्द्रियः यजमानः सम्पद्यते यद् अनाश्वान् उपवसेत् यदि सः नैव अश्नामीति पूर्णतया उपवासं कुर्यात् क्षोदकः स्यात् दुःखितः स्यात् यद् अश्नीयात् यदि सः नैव उपवासं करोमीति अशनमेव कुर्यात् ग्राम्यानपि रुद्रोऽस्य पशून् अभिमन्येत रुद्रः क्रोधाभिमानी देवः अस्य पशून् सर्वान् हिंस्यात् अतः अपोष्णाति इति अन्यो अपि विधिः श्रुत्या दर्शितः आरण्यस्याश्नाति इति एको विधिः किमपि नाश्नाति आरण्यं ग्राम्यं च नाश्नाति केवलम् अपः अश्नाति तन्नेव अशितं नैव अनशितम् अपोषणेन अशितमिव अभूत् अन्नस्य अभक्षणेन अनशितमपि प्राप्तं न क्षोदुको भवति नास्य रुद्रः पशून् अभिमन्यते इति तस्य उभयस्यापि परिहारः श्रुत्या दर्शितः अतः पूर्वेद्युः देवतानां यागस्य यागात् पूर्वेद्युः यजमानेन एवं रूपम् उपवास व्रतं श्रुत्या उपदिष्टं तत्र उपवासस्य अर्थः एषः सर्वोऽयं पुरुषः अन्नमयः अन्नमेव अस्माभिः भक्षितम् अन्नमेव शरीररूपेण विपरिणमते यत्र वयम् उपवसामः तदा अस्मानेव तत्र जुहवाम होमं करवाम सूत्रकारेण सोमस्य दीक्षासमये उक्तं यदस्य अङ्गानां हीयते जुहोत्येव तदिति विज्ञायते यत्र यत्र उपवासेन एषः आत्मानं क्लेशयति तेन सः स्वयम् आहुतिरूपेण देवेभ्यो अर्पितवान् भवति अतः उपवासो नाम ईदृशः महान् नियमः अत्रापि यजमानः तदर्थं नियमं गृहीत्वा केवलम् आरण्यस्याशनं वा अथवा केवलम् अपोषणं वा कृत्वा देवानामर्थे अहम् एतद्रूपं व्रतं गृहीतवान् अस्मि भवद्भ्यः इति निवेदयति मन्त्रेण एतावत्पर्यन्तं कृत्वा पूर्वेद्युः कर्म सन्तिष्ठते।